अथ श्रीकृष्णाष्टोत्तरशतनामस्तोत्रस्य नारायण ऋषिः अनुष्टुप् छन्दः श्रीगोपालकृष्णो देवता। श्रीकृष्णकमलानाथो वासुदेवः सनातनः वसुदेवात्मजपुण्यो लीलामानुषविग्रहः श्रीवत्सकौस्तुभधरो यशोदावत्सलो हरिः चतुर्भुजात्तचक्रासि गदाशङ्खाद्युदायुधः देवकीनन्दनश्रीशो नन्दगोपप्रियात्मजः यमुनावेगसंहारी बलभद्रप्रियानुजः पूतनाजीवितहरः शकटासुरभञ्जनः नन्दव्रजजनानन्दी सच्चिदानन्दविग्रहः नवनीतविलिप्ताङ्गो नवनीतनटो नघः नवनीतनवाहारो मुचुकुन्दप्रसादकृत् षोडशस्त्रीसहस्रेशस्त्रिभङ्गी मधुराकृतिः शुकवागमृताब्धीन्दुर्गोविन्दो योगिनां पतिः वत्सपादहरोऽनन्तो धेनुकासुरभञ्जनः त्रिणीकृततृणावर्तो यमलार्जुनभञ्जनः उत्तालतालभेत्ता च तमालश्यामलाकृतिः गोपगोपीश्वरो योगी कोटिसूर्यसमप्रभः इळापतिः परं ज्योतिर्यादवेन्द्रो यदूद्वहः वनमालीपीतवासाः पारिजातापहारकः गोवर्धनाचलोद्धर्ता गोपालः सर्वपालकः अजो निरञ्जनः कामजनकः कञ्जलोचनः मधुहा मथुरानाथो द्वारकानायको बली वृन्दावनान्तः सञ्चारी तुलसीदामभूषणः स्यमन्तकमणेर्हर्ता नरनारायणात्मकः कुब्जागन्धानुलिप्ताङ्गो मायी परमपूरुषः मुष्टिकासुरचाणूरमल्लयुद्धविशारदः संसारवैरी कंसारिर्मुरारिर्नरकान्तकः अनादिब्रह्मचारी च कृष्णाव्यसनकर्षकः शिशुपालशिरश्चेत्ता दुर्योधनकुलान्तकः विदुराक्रूरवरदो विश्वरूपप्रदर्शकः सत्यवाक्सत्यसङ्कल्पः सत्यभामारतो जयी सुभद्रापूर्वजो विष्णुर्भीष्ममुक्तिप्रदायकः जगद्गुरुर्जगन्नाथो वेणुनादविशारदः वृषभासुरविध्वंसी बाणासुरकरान्तकः युधिष्ठिरप्रतिष्ठाता बर्हिबर्हावतंसकः पार्थसारथिरव्यक्तो गीतामृतमहोदधिः काळीयफणमाणिक्यरञ्जितश्रीपदाम्बुजः दामोदरो यज्ञभोक्ता दानवेन्द्रविनाशनः नारायणः परं ब्रह्म पन्नगाशनवाहनः जलक्रीडासमासक्तगोपीवस्त्रापहारकः पुण्यश्लोकस्तीर्थपादो वेदवेद्योदयानिधिः सर्वतीर्थात्मकः सर्वग्रहरूपी परात्परः एवं श्रीकृष्णदेवस्य नाम्नामष्टोत्तरं शतम्।
कृष्णेन कृष्णभक्तानां गीतं गीतामृतं पुरा स्तोत्रं कृष्णप्रियतमं श्रुतं तस्मान्मया परम् कृष्णनामामृतं नाम परमानन्दकारणम् इति बाधादिदुःखघ्नं परमायुष्यवर्धनम् दानं व्रतं तपस्तीर्थं यत्कृतं त्विह जन्मनि जपतां शृण्वतामेतत् कोटिकोटिगुणं भवेत् पुत्रप्रदमपुत्राणामगतीनां गतिप्रदं धनावहं दरिद्राणां जयेच्छूनां जयावहम् शिशूनां गोकुलानां च पुष्टिदं पुण्यवर्धनं बालरोगग्रहादीनां शमनं शान्तिमुक्तिदम् समस्तकामदं सद्यकोटिजन्माघनाशनम् अन्ते कृष्णस्मरणदं भवता पत्रयापहम् कृष्णाय यादवेन्द्राय ज्ञानमुद्राय योगिने नाथाय रुक्मिणीशाय नमो वेदान्तवेदिने इमं मन्त्रं जपन्नित्यं व्रजं स्तिष्ठन्दिवानिशि सर्वग्रहानुग्रहभाक् सर्वप्रियतमो नरः पुत्रपौत्रैः परिवृतः सर्वसिद्धिसमृद्धिमान् निर्विश्य भोगानन्तेऽपि कृष्णसायुज्यमाप्नुयात् इति श्री नारद पञ्चरात्रे उमामहेश्वर संवादे धरणीशेष संवादे श्रीकृष्णाष्टोत्तरशतनामस्तोत्रं सम्पूर्णं श्रीकृष्णार्पणमस्तु।